श्री गणेशाय नमः। अथ श्री मनोरथ सिद्धिप्रद गणेश स्तोत्र। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान् तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च चौरवद्भोगकर्ता त्वं तेन ते वाहनं परं मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परं वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परां। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परां। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे। असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसङ्गितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परां। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परां। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परं। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परं। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परं। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परं। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे। असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसङ्गितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परं। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परं। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै। दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परं। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परं। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परां। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परां। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे। असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परां। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परां। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परं। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परं। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परं। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परं। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे। असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परं। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परं। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परं। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परं। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परं। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परं। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे। असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परं। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परं। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परं। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परं। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परां। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परां। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे। असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परां। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परां। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परं। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परं। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परां। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परां। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु। स्कन्द उवाच। नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे। असम्प्रज्ञानमूर्ध्ने ते तयोर्योगमयाय च। वामाङ्गभ्रान्तिरूपा ते सिद्धिः सर्वप्रदा प्रभो। भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके। मायासिद्धिस्तथा देवो मायिको बुद्धिसंगितः। तयोर्योगे गणेशान त्वं स्थितोऽसि नमोऽस्तु ते। जगद्रूपो गकारश्च अणकारो ब्रह्मवाचकः। तयोर्योगे हि गणपो नाम तुभ्यं नमो नमः। चतुर्विधं जगत्सर्वं ब्रह्म तत्र तदात्मकं। हस्ताश्चत्वार एवं ते चतुर्भुज नमोऽस्तु ते। स्वसंवेद्यं च यद्ब्रह्म तत्र खेलकरो भवान्। तेन स्वानन्दवासी त्वं स्वानन्दपतये नमः। द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः। चौरवत्तेन ते भूद्वै मूषको वाहनं प्रभो। जगति ब्रह्मणि स्थित्वा भोगान् भुङ्क्षि स्वयोगगः। जगद्भिर्ब्रह्मभिस्तेन चेष्टितं ज्ञायते न च। चौरवद्भोगकर्ता त्वं तेन ते वाहनं परां। मूषको मूषकारूढो हेरम्बाय नमो नमः। किं स्तौमि त्वां गणाधीश योगशान्तिधरं परां। वेदादयो ययोः शान्तिम् अतो देवं नमाम्यहम्। इति स्तोत्रं समाकर्ण्य गणेशस्तमुवाचः। वरं वृणु महाभाग दास्यामि दुर्लभं ह्यपि। त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत्। मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा। यं यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः। पठते शृण्वते नित्यं कार्तिकेय विशेषतः। श्रीगणेशार्पणमस्तु।